शङ्खमृण्णत्रके चक्रेतके रटाकनर्वागदाधरैत्यस्त्रम् रथाङ्गपाणिरक्षोभेति नेत्रम् त्रिसामासामगस्सामेति कवचम् आनन्दम् परब्रह्मेति योनिः ऋतुः सुदर्शनकालयति दिग्बन्धः श्रीविश्वरूपैति ध्यानम् श्रीमहाविष्णुप्रीत्यग्रे सहस्रनामदेवी सहस्रनामजपविनियोगः ध्यानम् शीलोधर्मप्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानाम् मालाकृत्तासनस्तस्फटिकमणिमौक्तिकैर्मण्डिताङ्गः स्वप्नैरप्रैरतप्रैरुपरिमिरचिरैर्मुक्तपीयूषवदनैः आनन्देन पुण्यहरिजनगदा शङ्खपाणिर्मुकुन्दः भूपादौ यस्य नाभिर्वेदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावसाशिरोद्यौ मुखमभिदहनो यस्य वासेयमब्धि अन्तस्तं यस्य नरकागो भोगिरजरवैत्रै चित्रं ब्रह्मण्यतेनं त्रिभुवनवक्षं विष्णुईशं नमामि। ओम नमो भगवते वासुदेवाय। ओम शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विशाखारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिरुध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सबीतवस्त्रं सरसीरुवेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पालितकौसेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिकाङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्याममायताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्गितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। ॐ श्री गुरुभ्यो नमः। ओम नमो भगवते वासुदेवाय। ओम उद्भव क्षोभणो देवः। ओम श्रीराम राम राम। ओम विश्वस्मै नमः। ओम विश्वं विष्णुर्वशक्तारौ भूतभव्य भवत्प्रभु भूतकृद्भूतकृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां चरमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुश्रीमान् केशवः पुरुषोत्तमः सर्वसर्वस्य भूतादिर्निरत्ययः सम्भवो वामनो भक्तः प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्य कृष्णराक्षो महासनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो वरप्रभुः विश्वकर्मा मनुष्वस्तास्तविष्टस्तविरोधः अग्राह्यस्यास्वतः कृष्णो लोहिताक्षप्रदत्तनः प्रभूतस्य